दिनं देवपतिर्यदा तैर्मन्त्रिभिर्मन्त्रहितैः नियुक्तैः वृतोऽनुरक्तैः कुशलैः समर्थैः सपाधिवो दीप्तिमनाक्षयुक्तः तेजोमयैर्निर्विद्योदितोऽर्कः तैर्मन्त्रिभिर्मन्त्रहितैः नियुक्तैः वृतोऽनुरक्तैः कुशलैः समर्थैः सपाधिवो दीप्तिमवापयुक्तः तेजोमयैर्निर्विद्योदितोऽर्कः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे सप्तमः सर्गः। వాల్మీకి మహర్షి రచితమైన ఆది కావ్యమైన శ్రీ రామాయణమునందరి బాలకాండములందు 7వ సర్గము సమాప్తము. ఆధాః श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे अष्टमः सर्गः। तस्य त्वेन प्रभावस्य धर्मज्ञस्य महात्मनः सुतातं तस्य मानस्य नासे ध्वंसकरसुतः चिन्तयानस्य तस्यैवं बुद्धिरासीन् महात्मनः सुतादां हयमेदेन किमर्थन्न यजाम्यहं सदस्थितां मतिं कृत्वा यस्तव्यमिति बुद्धिमान् मन्त्रिभिः सह धर्मात्मा सर्वैरेव कृतात्मभिः ततो ब्रवीदिदं राजा सुमन्त्रं मन्त्रिसत्तमम् शीघ्रमादाय मे सर्वान् गुरूंस्तान् पुरोहितान् ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः समानयः सतान् सर्वान् समस्तान् वेदसारदान् सुयज्ञं वामदेवं च जाबालीमदकाश्यपं पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा इदं धर्मार्थसहितं श्लक्ष्णं वचनमब्रवीत् मम नालभ्यमानस्य पुत्रार्थं नास्ति वै सुखं तदर्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा कथं प्राप्स्याम्यहं कामं बुद्धिरत्र विचार्यताम् ततः साद्विति तद्वाक्यं ब्राह्मणां प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे प्रातिरस्य मुखाच्युतम् ऊचुश्च परमप्रीताः सर्वे दशरथं वचः संवारा सम्म्रियन्तां ते दुर्गश्च विमुच्यताम् सर्वदा प्राप्यसे पुत्रान् अभिप्रेतान् च पार्थिवा तस्य ते धर्मके बुद्धिः इयं पुत्राधमागतः ततः प्रीतो भवद्राजा श्रुत्वा तद्विजभाषितम् अमात्यं च ब्रवीद्राजा हर्षपर्याकुलेक्षणः संवारा सम्म्रियन्तां मे गुरूणां वचनादिह समर्थानिष्ठचाशाश्वं सोपाध्यायो विमुच्यतां सरैवाष्टोत्तरे तीरे यज्ञभूमि विधीयतां शान्तया चाभिवर्धन्तां यथा कल्पं यथा विधि शक्य प्राप्तुमयं यज्ञः सर्वेणापि महीक्षिता नापराधो भवेत् कष्टः यदस्मिन् क्रतुसप्तमे छिद्रं हेरुगयन्तैत्र विद्वांसो ब्रह्मराक्षसः निहतस्य च यज्ञस्य सद्यकर्ता विनश्यते तद्यथा विधि पूर्वं मे क्रतुरेष समाप्यते तदा विधानां क्रियतां समर्था करणेष्विह तदेहि चाब्रुवन् सर्वे मन्त्रिणः श्रद्ध्य पूजयन् प्रार्थिवेन्द्रस्य तद्वाक्यं यदा ज्ञप्तं निसंयते तदा द्विजास्ते धर्माज्ञा वर्धयन्तो नृपोत्तमम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यदागतम् विसर्जयित्वा तान् विप्रान्